श्रीचन्द्राष्टविंशतीनां स्तोत्रं चन्द्रस्य शृणुनामानि शुभदानी महीपते यानि श्रुत्वा नरो दुःखान् मुच्यते नात्र संशयः सुधाकरो विदुषो मो ग्लो लोकप्रियसुभ्रभानुश्च चन्द्रमारोहणीपतिः शिहिमकरो राजा द्विजराजोनिशाकरः आत्रेय इन्दुशीतांसु रोषधीशकलानिधिः जैवात्रिको रमा भ्राता क्षीरोदार्णवशम्भवः नक्षत्रनायकशम्भो शिरश्चूडामणिर्विभुः तापहर्ता न भो तापहर्ता नामान्येतानि यः पठेत् प्रत्यहं भक्तिसंयुक्त तस्य पीडा विनश्यति तद्दिने च पठेत् अस्तु सर्वे शमीहितं ग्रहादीनां च सर्वेषां भवे चन्द्रबलं सदा चन्द्रस्य शृणुनामानि सुभदानि महीपते यानि श्रुत्वा नरो दुःखान् मुच्यते नात्र संशयः सुधाकरो विधूषोमो ग्लौरजकुमुदप्रियः लोकप्रियः सुब्रभानुश्चन्द्रमारोहणीपतिः शसीहिं करो राजा द्विजराजो निशाकरः आत्रेय इन्दुशीतांसु रोषधीशकलानिधिः जैवातृकोरमाभ्राता क्षीरोदार्णवशम्भवः नक्षत्रनायकशम्भो शिरश्चूडामणिर्विभुः तापहर्ता नभोदीपो नामान्ये तानि यः पठेत् प्रत्यहं भक्तिसंयुक्त तस्य पीडा विनश्यति तद्दिने च पठेत् अस्तु लभेत् सर्वे शमीहितं ग्रहादीनां च सर्वेषां भवे चन्द्रबलं सदा इति श्रीचन्द्राष्टविंशतीनां स्तोत्रं सम्पूर्णम्